अस्मद्गुरुभ्यो नमः। ब्रह्मादीनां गुरुं पूर्वम् इंदिरा गृहमेधिनं पाञ्चरात्र प्रवक्तारं वन्दे नारायणं प्रभुं। विश्वक्सेनं दधातार्थं भरद्वाजं कपिञ्जलं वसिष्ठाजमुनीन् वन्दे पाञ्चरात्र प्रवर्तकान्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य दुरदवक्त्राद्याः पारिषद्याः परश्वरं विघ्नं निघ्नन्तु सततं विश्वक्सेनं नमाश्रये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रिगं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्भृवानि दुर्मधुर्मम स्मृते सकलकल्याणभाजनै यत्र जायते पुरुषं नमजं नित्यं व्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनो हरिः। लाभस्तेषां नियस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीलक्ष्मीनारायणाभ्यां नमः। श्री सीतारामाभ्यां नमः। श्री भूनीला समेत स्वर्णगिरि श्री वेंकटेश्वर स्वामिने नमः। श्री मदनंदगरुड विश्वक्सेनाधिपत्य परिवारेभ्यो नमः। श्री केशवादि चतुर्विंशति मूर्तिभ्यो नमः। श्री चंडादि द्वारपालकेभ्यो नमः। श्री परांकुश बलगालयामुनेति वरापुर पूर्वाचार्येभ्यो नमः। सर्वेभ्यो श्री वैष्णवेभ्यो महाभागवतेभ्यो नमः। इति नमस्कारं कुर्यात्। गर्भेश्वासेन गर्भाधारयमानः पवित्रबाणिः आचार्यः प्राणानायम्यः। ब्रह्मभूर्भुवस्वरो पूर्वोक्तेमङ्गलविशेषण विशिष्टायामस्यां शुभदुभौ भगवदाग्नेय भगवद्गैङ्गर्यार्गं श्री गोविन्द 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 श्री महाविष्णोराग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवाराहकल्पे दैवस्वतमन्वन्तरे कलियुगे प्रथमवारे जम्बूद्वीपे भरतवर्षे भरतखण्डे सकाब्दे मेरोर् दक्षिणे दिग्भागे श्री पद्मावती गोदादेवी समेत स्वर्णगिरि श्री वेंकटेश्वर स्वामिनः सहस्रदीपालंकरण मंडपे अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री बृहवारी षष्ठ संवत्सराणां मध्ये षष्ठ श्री क्रोधिनाम संवत्सरे दक्षिणायने हेमंत ऋतौ मार्गशीर्ष मासे शुक्लपक्षे शुभदिनवद्य इंदुवासरे शुभवासरे शुभनक्षत्रे शुभयोग शुभकरणे विशेषण विशिष्टायामस्यां शुभदुधौ अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य देवदेवस्य जगद्गुरुं विनः जगद्रक्षणार्थं लीलयावदेवस्य श्रीपद्मावती गोदादेवी समेत स्वर्णगिरि श्रीवेङ्कटेश्वर स्वामिनः सहस्रदीपालङ्करण आराधनकर्मणि मम योग्यता सिद्धिरस्तु भवन्तो महान्तो न गृह्णन्तो तथास्तु। एतेषां भक्तानां गोत्रोद्भवस्य पेरुशुक्लगोत्रोद्भवस्य मानेपल्ली रामाराव नामधेयस्य धर्मपत्नी समेतस्य विजयलक्ष्मी नाम्न्याः यजमानस्य ज्येष्ठपुत्रस्य मुरलीकृष्णनामधेयस्य धर्मपत्नी समेतस्य श्रीलता नाम्न्याः सुनैना नाम्न्याः वंशीकृष्णनामधेयस्य यजमानस्य कनिष्ठपुत्रस्य गोपीकृष्णनामधेयस्य ममता नाम्न्याः गौरवकृष्णनामधेयस्य वैभवकृष्णनामधेयस्य एतेषां सहगुणमानां सह बान्धवानां సహగుణమానాం సహబాంధవానాం. ఈ కింద ఉండేటటువంటి భక్తులంతా కూడా తమ తమ గోత్రనామాలు ఒకసారి మనసులో స్మరణ చేసుకోండి. సహగుణమానాం సహబాంధవానాం క్షేమస్థైర్యధైర్యవీర్య విజయాభయాయురారోగ్యష్టైశ్వర్య ధనధాన్య ధనగణగవస్తువాహనాభివృద్ధ్యర్థం ఆనందాభివృద్ధ్యర్థం పుత్రపౌత్రాభివృద్ధ్యర్థం శ్రీ పద్మావతి గోదాదేవి సమేత స్వర్ణగిరి వెంకటేశ్వర స్వామినః పరిపూర్ణ కృపాకటాక్షసిద్ధ్యర్థం శ్రీ స్వామి ప్రీత్యర్థం సహస్రదీపాలంకరణ ఆరాధనం కరిష్యేతి సంకల్ప్య. ఓం
हिरण्यगर्भस्समवर्तदाग्ने भूतस्य गातः पतिरेकासेत् सदाधारपृथिवीन्द्रियमते मां कस्मै देवाय हविषा विधेम तरङ्गपात्रासादनं कुर्यात् ओम शन्नो देवीरभिष्टायावो भवन्तु भीतये शय्यारभिस्रावन्तु नः ओम श्रीं श्री अर्घ्यरूपिण्यै नमः अर्घ्यं परिकल्पयामि गंगायै पुत्रप्रियकरायै बाध्यरूपिण्यै नमः सरस्वत्यै अमृतरूपिण्यै आचमनीयात्मन्यै नमः वरुणाय स्नानीयात्मने नमः शान्ते शुद्धोदकरूपिण्यै नमः इति शुद्धोदकं परिकल्पयामि तस्मिन् अर्घ्यपात्रादन्यपात्रे किञ्चित् जलं स्वीकृत्य वैकुण्ठात् विरजाननं ध्यात्वा ॐ विरजायै नमः गच्छागच्छागच्छेत्यावाह्य आगतान्तानभ्यर्च्य गन्धपुष्पधूपदीपैराविधिरभ्यर्च्य अष्टाक्षर्य सप्तवारमभिमन्त्र्य ओम् अर्घ्यादिपात्रे किञ्चित् जलं निक्षिप्य शेषजलेन पूजा द्रव्यानेवमात्मानं च प्रोक्षयेत् ओम अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरश्रुतिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः विक्रामणाकारशं विष्णोरस्य वाजिनः सुरभिनो मुखाकरप्रणायोगो सुदारसत् तेलङ्गा श्री स्वामिनः ध्यानं कुर्यात् विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ ध्यायामि ध्यानं समर्पयामि ओम प्रणाम स्वागत प्रतिमा स्थापना अभिमुखीकरण मुद्रा प्रदर्श्य हृदयाय नमः शिरसे स्वाहा शिखाय दशड कवचाय हुं नेत्राभ्यां वौषड अस्त्राय फड किरीट कुण्डल वनमाला श्रीवत्स कौस्तुभ चक्र शंख गदा पद्म पादाग्रे गुरुमुद्रा प्रदर्शयेत् श्री श्रीनिवास परब्रह्मणे नमः हस्तयोरर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि दिव्य तिरुमुखमण्डले त्रिवारं शुद्धाचमनीयं समर्पयामि औपचारिकेन स्नानं समर्पयामि ओमापोहिष्ठामयो भुवस्तान ऊर्जेदधातर महेरणाय चक्षसे योपशिवतमोरसस्तस्य भादय देहनः विशदेरिव मातरः तस्मारङ्गमामवो यस्य क्षयाय जन्मथा आभोजनयधातुरः स्नानान्तरं शुद्धाचमनीयं समर्पयामि वस्त्रार्थमुपवेदार्थम् अक्षतान् समर्पयामि ऊर्ध्वबन्धार्थम् अक्षतान् समर्पयामि सर्वाभरणलङ्कादनार्थम् अक्षतान् समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमादिविलेपनं समर्पयामि गन्धं समर्पयामि ओं गन्धद्वारान्धराधर्षान् नित्यपुष्टाङ्गरीषणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् अथा पुष्पैः पूजयामि ओं केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अधोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः समस्त परिवाराय सर्वदिव्य मंगल विग्रहाय स्वर्णगिरि श्री वेंकटेश्वर स्वामिने नमो नमः नानाविध परिमल पत्र पुष्पाणि समर्पयामि अथ धूपमाग्रापयामि ओम मूर्धानं दिवारतिं पृथिव्यावये
वैश्वानरमुदाय जातमग्निं कविगो सम्राजमधुभुञ्जनानामासन्नापात्रन्दरेन्द्रदेवाः साक्षात् प्रत्यक्षदेवं सन्दर्शयामि ओम उद्दीप्य जातमेव पद्मनिरुर्ब्रह्म पशोगश्च मह्यमावह जीवनं च दिशो दिशा धूपदीपान्तरशुद्धाचमनीयं समर्पयामि यथा भागशः अत्रोपस्थिता नारिकेलफलं निवेदयामि प्रोक्ष्य परिशुच्य शोषणदाहर प्लावनादिपूर्वशोध्य सुरभिमुद्रयामन्वे वृत्त्या देवस्य क्लासविदस्य समे अश्विनोर्बाहुभ्यां पूष्णहस्ताभ्यामादवे मध्ये मध्ये दानीं समर्पयामि उत्तरापोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि ओमतो देवा वन्दनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः वज्रवैडूर्यालङ्करणं मणिहारं महाद्भुतं सन्तोषमे प्रतीक्षणमुयिका शुभप्रदमुगा नीवु रागसिरुल वेडुका సంతోషం ప్రతిక్షణం మానిపల్లి జ్యువెలర్స్